वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। तान्त्रिककारणतः किञ्चित् विलम्बः जातः, तदर्थम् आदौ क्षमां प्रार्थये। वयं शुद्धिकौमुदी पुस्तके सप्तमम् अध्यायं परिशीलयन्तः आस्म। सप्तमः अध्यायः, तत्र एकं पृष्ठं समाप्तं, 81 पृष्ठं, तस्य किञ्चित् परिशीलनं करणीयमस्ति। वाक्यमस्ति, सः वस्त्रं प्रक्षालयित्वा पठितुम् उद्युक्तः। वस्त्रं प्रक्षालयित्वा पठितुम् उद्युक्तः। प्रक्षालयित्वा इति न वक्तव्यं, प्रक्षाल्य इति प्रयोक्तव्यं। प्रक्षाल्य। प्रक्षालयित्वा इति अपशब्दः। क्षलधातुः अत्र प्र उपसर्गपूर्वकः इत्यतः क्त्वा प्रत्ययस्य ल्यबादेशः। समासे अनञ्पूर्वे क्त्वो ल्यप् इति सूत्रेण। अतः धातोः उपसर्गपूर्वकत्वे ल्यप् स्यादेव। तस्मात् प्रक्षाल्य इति रूपम्। वस्तुतः एतादृशाः केचन प्रयोगाः वाल्मीकिरामायणेपि दृश्यन्ते, किन्तु ते असाधवः इति अस्माभिः न वक्तव्यं। ते तु आर्षाः प्रयोगाः। किन्तु आर्षप्रयोगः अस्ति इति कारणतः वयं तथा प्रयोगं कर्तुं न शक्नुमः। अस्माभिः क्रियते चेत् सः शब्दः अपशब्दः एव। लेपः स्थाने क्त्वा प्रयोगः अन्येषु अपि केषुचित् स्थलेषु बहुभिः क्रियमाणः दृश्यते। यथा कानिचित् उदाहरणानि दर्शितानि सन्ति। परिवर्तयित्वा इति न वक्तव्यं, परिवर्त्य इति वक्तव्यं। किमर्थमिति चेत् परि इति उपसर्गः, वृत्तधातुः, लेप् प्रत्ययः भवति चेत् परिवर्त्य। केवलं वर्तते चेत् वर्तयित्वा भवति, किन्तु परिवर्तयति, परिवर्त्य। समापयित्वा इति केचन वदन्ति। सम् उपसर्गः आप धातुः, समाप्य इति। परिवेशयित्वा, परिवेश्य इति वक्तव्यं। प्रकटयित्वा तथापि न वक्तव्यं, प्रकटय्य। प्र इति उपसर्गः अस्ति। उत्पादयित्वा, उत् इति उपसर्गः अस्ति, अतः लेबन्तम् उत्पाद्य इति वक्तव्यम्। प्रदर्शयित्वा, प्र इति उपसर्गः दृशिधातुः, अतः प्रदर्श्य इति रूपम्। संघटयित्वा, सम् उपसर्गः अस्ति, घटधातुः, अतः संघटय्य इति। सम्मार्जयित्वा, अत्रापि सम् इति उपसर्गः मृजूशुद्धौ धातुः, सम्मार्ज्य इति रूपं भवति। उद्घाटयित्वा इति न भवति, उद्घाट्य इति वक्तव्यम्। प्रार्थयित्वा इति न वक्तव्यं, प्रार्थ्य इति वक्तव्यम्। केषाञ्चित् भ्रमः भवति, तदर्थं वयम् अन्यमेकं मार्गम् आश्रयामः। कः मार्गः इति चेत् सम् उपसर्गम् एक्स्ट्रा योजयामः, तदा सम्प्रार्थ्य इति वदामः। तदा संशयः न भवति। प्रार्थ्य इति भवति वा न भवति वा, संशयस्य परिहारः भवति। सम् इति उपसर्गमपि योजयामः, अन्यम् उपसर्गं सम्प्रार्थ्य इति वदामः, संशयः न भवति तदा। एवम् अभवत्। अग्रिमं वाक्यमस्ति, सः मित्रं प्रेषयित्वा आगतवान्। मित्रं प्रेषयित्वा आगतवान् इत्युक्ते प्रेषयित्वा इति भवति वा न वा इति संशयः भवति। इदमिदानीं पूर्वं यदुक्तमस्ति, उपसर्गः अस्ति चेत्
अनन्तरं क्त्वा स्थाने लेप् भवति इत्युक्तमस्ति। सर्वाणि उदाहरणानि दर्शितानि सन्ति। इदानीम् उच्यते प्रेषयित्वा इति। प्र इति उपसर्गः खलु, अतः अत्रापि लेप् भवेत् खलु, प्रेषयित्वा इति रूपं न भवेत् खलु इति प्रश्नः भवति। तस्य उत्तरं प्रेषयित्वा इति शुद्धमेव। कथम् इति चेत् प्रेषयति इत्यत्र न हि प्र इत्येषः उपसर्गः। अत्र प्र इति उपसर्गः नास्ति, प्रत्युत धात्वङ्गमेव। तर्हि धातुः कः इति चेत् प्रेषृ इति धातुः। गत्यर्थकः सः, प्रेषृगतौ इति धातुः। उपसर्गाभावात् न लेप्। लेप् कदा भवति इति चेत् उपसर्गः अस्ति चेदेव। उपसर्गाभावात् न लेप् अपि तु क्त्वा एव। प्रेषयित्वा इति रूपम्। प्रविशति, प्रभवति इत्यादिषु प्र इत्येषः उपसर्गः। अतः प्रेषयति इत्यत्रापि उपसर्गः एव स्यात् इति केषाञ्चित् भ्रान्तिः। अतः ते प्रेषयित्वा इति रूपम् अशुद्धं मन्यन्ते। तत् असत्। प्रेषयित्वा रूपं तु शुद्धमेव। अन्ये केचन वदन्ति प्रेष्य इत्यत्र प्र इति उपसर्गः, इषगतौ इति धातुः, तस्य धातोः निचि क्त्वा प्रत्ययस्य लेबादेशः, तदा प्रेष्य इति रूपं सिद्ध्यति इति वदन्ति। प्रेष्य इत्यपि रूपं भवति इति वदन्ति। प्रेष्य इति प्रयोगे न अस्माकमपि विप्रतिपत्तिः। प्रेषयित्वा इत्येतदपि शुद्धमेव इत्यत्र नैर्भर्यम् अस्माकम्। अतः पूर्वतन पृष्ठे सः मित्रं प्रेषयित्वा आगतवान् इत्यस्य अनन्तरं ग्रन्थकारः लिखितवान् अस्ति प्रेषयित्वा इति शुद्धमेव इति लिखितवान् अस्ति। तत्रैव तात्पर्यं तस्य। प्रेष्य इति न भवति इति कथने तस्य तात्पर्यं नास्ति। प्रेषयित्वा इति शुद्धम् इति कथने तात्पर्यम्। अन्यप्रकारेण प्रेष्य इत्यपि कश्चन साधयति चेत् साधयतु नाम। अग्रिमं वाक्यं। विषयं साकल्येन अज्ञाय किमपि न वक्तव्यम्। साकल्येन संपूर्णं विषयम् अज्ञाय किमपि न वक्तव्यम्। अज्ञाय इति अपशब्दः, अज्ञात्वा इति वक्तव्यम्। न ज्ञात्वा अज्ञात्वा इति नञ् समासः अत्र। लेप् तु नञ् समासे न भवति। लेप् नञ् समासे न भवति, अपि तु अनञ् समासे एव। समासे अनञ् पूर्वे क्त्वो लेप् इति सूत्रम्। अनञ् पूर्व शब्दस्य निवेशनात्। अनञ् पूर्वे इत्यस्ति। नञ् पूर्व समासः अस्ति चेत् तस्य क्त्वा इत्यस्य लेप् न भवति इति तात्पर्यम्। तस्मात् नञ् समासपूर्वकः क्त्वा प्रत्ययः यत्र भवति तत्र लेप् न करणीयः। अज्ञात्वा, ज्ञात्वा इति क्त्वान्तं यदस्ति तत्पूर्वं नञ् अनयोः समासः भवति, तदा तु अज्ञात्वा इत्येव रूपं भवति, अज्ञाय इति न भवति। किन्तु विज्ञाय इति भवति। विज्ञाय इति तु वि इति उपसर्गः। अज्ञाय अत्र तु नञ्, नञः अकारः आगतः अस्ति, ज्ञातव्यम्। अग्रिमं वाक्यमस्ति सः गीतं विरच्य प्रसिद्धिं गतः। गीतं विरच्य, गीतस्य रचनं कृत्वा इत्यर्थे। सः गीतं विरच्य प्रसिद्धिं गतः। विरच्य इति अपशब्दः। विरचय्य इति प्रयोक्तव्यम्।
ण्यन्तात् लेपि नेः अनिति इति सूत्रेण णिचः लोपः स्यात्। यथा प्रपाठ्य विचार्य इत्यादयः। किन्तु यदा धातुः लघुपूर्वः भवति तदा णिचः लोपः न भवति, प्रत्युत अयादेशः भवति। धातुः लघुपूर्वः अस्ति चेत् णिचः लोपः न भवति, अयादेशः भवति। लेपि लघुपूर्वात् इति सूत्रेण। रच धातुः लघुपूर्वः, लघु नाम ह्रस्वं लघु, ह्रस्वाक्षरम् इत्यर्थः। अतः रच धातुः लघुपूर्वः, अतः विरचय्य इति रूपम्। एतादृशानि अन्यानि अपि रूपाणि यथा प्रकटयति, प्रकटय्य, प्रकट्य इति न, प्रकटय्य, लेखं पत्रिकायां प्रकटय्य प्रकाशयति। प्रशमयति, प्रशमय्य, प्रशमं कृत्वा इत्यर्थे, प्रशमय्य। विशदयति, विशदय्य। विगणयति, विगणय्य। अस्माकं दुःखं सर्वमपि अविगणय्य कार्यं कुर्मः इति वदामः। अविगणय्य, एवमेव विगणय्य। अवनमयति, अवनमय्य। शिरः अवनमय्य मा उपविशतु, उन्नमय्य उपविशतु, उन्नमय्य। संकलयति, संकलय्य। आकलयति, आकलय्य। आवरयति, आवरय्य। संदमयति, संदमय्य। संगमयति, संगमय्य। अत्र सर्वत्रापि धातुः लघुपूर्वः भवति, तस्मात् कारणात् अत्र लेपि सति मध्ये अयादेशः भवति, अयादेशः। तस्मात् यकारद्वयं श्रूयते, एतत् स्मर्तव्यम्। अग्रिमं वाक्यमस्ति, सः तत् पुस्तकं मुद्राप्य महतीं हानिम् अनुभूतवान्। पुस्तकस्य मुद्रणं कारितवान्, धनहानिः अभवत्। तत् पुस्तकं मुद्राप्य महतीं हानिम् अनुभूतवान्। मुद्राप्य इति अपशब्दः, मुद्रयित्वा इति वक्तव्यं, मुद्रयित्वा। मुद्रां करोति इति मुद्रयति, तत्करोति तदा चष्टे इति वार्तिकेन णिच्। तस्य क्त्वा प्रत्यये मुद्रयित्वा इति रूपम्। अतः उपसर्गः कोऽपि नास्ति इत्यतः लेपः अप्राप्तिः। समाद्युपसर्गयोगे तु सम्मुद्र्य इत्यादीनि रूपाणि भवेयुः। सम्मिति उपसर्गः अस्ति इति चिन्तयति चेत् सम्मुद्र्य इति वक्तव्यं भवति। केचन अत्र पुकम् इच्छन्ति, पुक् आगच्छति इति वदन्ति, तदा मुद्रापयति इति रूपम्। तदापि मुद्रापयित्वा इति क्त्वान्तमेव रूपं, न तु लेबन्तम्। किमर्थम् इति चेत् अत्रापि उपसर्गस्य अभावात् लेपः अप्राप्तिः। लेप भवेत् इत्युक्ते उपसर्गः भवेदेव। उपपदम् अन्यत् किञ्चित् पदमस्ति इति कारणतः न भवति। उपसर्गः अस्ति चेदेव लेप प्राप्तिः भवति। अग्रे, सः मुखं परिवृत्य दृष्टवान्, मुखं परिवृत्य दृष्टवान्। परिवर्त्य इति प्रयोक्तव्यम्, मुखं परिवर्त्य। परिवृत्य इति प्रयोगः भवति, किन्तु सः प्रयोगः अत्र अस्थाने। परिवर्तते इत्येतत् अकर्मकं, परिवर्तते। तस्य लेबन्तं रूपं भवति परिवृत्य इति।
उपर्युक्ते वाक्ये तो सकर्मकता आवश्यकी। किं परिवर्तयति सः? मुखं परिवर्तयति। मुखम् इति कर्म अपेक्षितम्, अतः सकर्मकर्म अपेक्षितम्। अतः ण्यन्तं रूपं प्रयोक्तव्यं। निजन्तं रूपं वर्तते इत्यस्य न परिवर्तयति इत्यस्य रूपम् अत्र अपेक्षितम्। ण्यन्तस्य परिवर्तयति इत्यस्य लेबन्तं रूपं परिवर्त्य इति भवति, न तु परिवृत्य। अतः कश्चन आह्वयति चेत् वयं मुखं परिवर्त्य पश्यामः, न तु परिवृत्य। अग्रिमं वाक्यम्। एतं विषयम् आधार्य मया एकः लेखः लिख्यते। एतं विषयम् आधार्य, आधारीकृत्य इत्यर्थे अत्र आधार्य इति प्रयोगः कृतः अस्ति। स च अस्थाने। आ इत्युपसर्गपूर्वकः धारणार्थकः दृञ् धातुः अत्र स्वार्थे निच्। तदानीं धात्वर्थः च आधारः भूत्वा आश्रयं दत्वा इति धात्वर्थः भवति। स च अर्थः अत्र न अभिप्रेतः। आश्रयं कृत्वा, आश्रयो भूत्वा इति न, आधारः भूत्वा इति न, आधारं कृत्वा आश्रयं कृत्वा इति अर्थः अत्र अभिप्रेतः। स च आधार्य इति पदात् न प्राप्यते। अतः एकं तु आधारं कृत्वा इति वक्तुं शक्यते, आधारीकृत्य इति वक्तुं शक्यते, विषयम् आश्रित्य इति वक्तुं शक्यते, आधार्य इति न वक्तव्यम्। अग्रिमं वाक्यम्। सैनिकः शत्रुं लक्ष्यीकृत्य शूलं क्षिप्तवान्। लक्ष्यीकृत्य, लक्ष्यीकृत्य इति प्रयोगः दोषाय। लक्ष्यीकृत्य यकारसहितं लक्ष्यीकृत्य इति प्रयोक्तव्यम्। यत् अलक्ष्यम् आसीत् तस्य लक्ष्यत्वसम्पादनमेव लक्ष्यीकरणं नाम। अलक्ष्यं लक्ष्यं कृत्वा लक्ष्यीकृत्य। लक्ष्यं नाम वेद्यत्वेन प्राप्यत्वेन वा इष्टं यदस्ति तद् लक्ष्यम्। लक्ष्यं नाम काचित् संख्या, 100, 1000, अनन्तरं 10,000, अनन्तरं लक्षम् इत्युच्यते। लक्ष्यम् इति काचित् संख्या। शूलक्षेपणावसरे लक्ष्यस्य नाम संख्यायाः न कापि प्रसक्तिः। अतः लक्ष्यशब्दः अत्र अस्थाने। प्रादेशिकभाषायां लक्ष्यशब्दस्य स्थाने लक्ष्यशब्दः प्रयुज्येत कदाचित्। कामं प्रयोगः भवतो तत्र, किन्तु संस्कृते तु लक्ष्यशब्दस्य प्रयोगः एव औचित्यम् आवहति। अतः तं लक्ष्यीकृत्य बाणप्रयोगं करोमि इति न वक्तव्यं, लक्ष्यीकृत्य बाणप्रयोगं करोमि इति वक्तव्यम्। अग्रिमं वाक्यं। भोः दीपं प्रज्वाल्य उपविश। गुरुः शिष्यम् आदिशन् अस्ति। भोः दीपं प्रज्वाल्य उपदिश। प्रज्वाल्य इति प्रयोगः न दोषाय। प्रज्वाल्य उपविश इति वक्तुं शक्यते। प्रज्वालयति इत्यत्र पक्षद्वयमस्ति। प्रज्वलयति ह्रस्वोपेतं रूपं, प्रज्वालयति दीर्घोपेतं रूपम्। एतद् उभयमपि शुद्धम् इति च क्रियापदप्रकरणे अस्माभिः दृष्टमस्ति। दीपं प्रज्वलयति, दीपं प्रज्वालयति, द्वयमपि शुद्धम् इति अस्माभिः पूर्वं चिन्तनं कृतमस्ति।
सोपसर्गे उपसर्गसहितं ज्वलयति ज्वालयति द्वयमपि शुद्धम् इति अस्तु नाम सोपसर्गे मितां ह्रस्वः इति पक्षः यदा आश्रीयते तदा प्रज्वलेः ल्यपि ल्यपि लघुपूर्वात् इति अयादेशे प्रज्वलय्य इति रूपं प्रज्वलय्य इति रूपं गण्यन्तात् निचि कृते सति प्रज्वालयति इति भवति इति पक्षः यदा आश्रीयते तदा तु ह्रस्वाभावात् न अयादेशः ततः प्रज्वाल्य इति लबन्तं रूपं तस्मात् प्रज्वाल्य इति रूपमपि साधु एव प्रज्वाल्य इत्यपि वक्तुं शक्यते प्रज्वलय्य इत्यपि वक्तुं शक्यते सामान्यतः दीपं प्रज्वाल्य आगच्छतु इत्यादिकं वदामः तत्र दोषः नास्ति इति अवगच्छामः चेत् पर्याप्तम् अग्रिमं वाक्यमस्ति सा गीतं गात्वा देवं नमस्कृतवती गीतं गात्वा गायति इति लट्लकारे क्रियापदं वदामः गायति गायतु इत्यादि क्त्वा प्रत्यये कृते सति गात्वा इति सहजतया वदामः गीतं गात्वा देवं नमस्कृतवती गात्वा इति अपशब्दः गीत्वा इति प्रयोक्तव्यम् किमर्थम् इति चेत् गै धातोः गायति इत्यत्र गै इति धातुः गै धातोः घुमास्था गापाज हातिसां हली इति सूत्रेण ईकारः भवति गै इति यदस्ति तद् गी इति भवति क्त्वा प्रत्ययस्य हलादित्वात् कित्वाच्च तस्मात् गीत्वा इति रूपं भवति गीतं गीत्वा उपविशतु गीतं गीत्वा देवं नमस्करोमि एतादृशवाक्यानि वक्तुं शक्यन्ते अग्रिमं वाक्यमस्ति पाचकः अन्नं परिविश्य गतः अन्नं परिवेश्य गतः किं वक्तव्यं परिविश्य गच्छति उत परिवेश्य गच्छति किं वक्तव्यम् इति प्रश्नः परिविश्य परिवेश्य इति उभयथा अपि साधु पाचकः परिविश्य गच्छति परिवेश्य गच्छति उभयथा अपि साधु किमर्थम् इति चेत् परिवेवेष्टि परिवेशयति इत्यनयोः समानार्थकता पाचकः परिवेवेष्टि अथवा पाचकः परिवेशयति द्वयोरपि अर्थः समानः एकत्र अण्यन्तः धातुः परिवेवेष्टि इत्यत्र ण्यन्तत्वं नास्ति अण्यन्तः धातुः अपरत्र परिवेशयति इत्यत्र ण्यन्तः धातुः ण्यन्ते निच् कृतः अस्ति स्वार्थे इति पूर्वम् उक्तम् एतत् सर्वं षष्ठे अध्याये क्रियापदविभागे सर्वं पुनः उक्तमस्ति अण्यन्तप्रकृतिकं नाम परिवेवेष्टि तस्य परिविश्य इति रूपम् ण्यन्तप्रकृतिकं परिवेशयति इति यदस्ति तस्य लेपि कृते सति परिवेश्य इति रूपम् अतः परिविश्य इत्यपि साधु परिवेश्य इत्यपि साधु उभयथा अपि साधुता क्वचित् परिविश्य परिवेश्य इति तालव्यषकारः लिख्येत परिविश्य परिवेश्य इति शकार तालव्यषकारः शङ्करः इति यद् लिखामः तत्र यः शकारः अस्ति सः तालव्यः शकारः परिविश्य परिवेश्य इति तालव्यषकारोपेतं रूपं केचन लिखेयुः तत्तु अशुद्धम्
उपविश्य इत्यादीनां सादृश्य भ्रमात् ते तथा लिखेयुः। आगच्छतु, उपविशतु, उपविश्य, पश्यतु, तत् सर्वत्र तालव्यः शकारः अस्ति। एवमेव तत् स्मरणवशात्, तत् संस्कारवशात् परिवेशयति इत्यत्रापि तालव्यशकारं वदेयुः केचन। किन्तु अत्र धातुः भिन्नः एव। उपविशति इत्यादिषु विषप्रवेशने धातुः, अत्र तु धातुः अस्ति विशिलृ धातुः। धातव्येव मूर्धन्यशकारः ष, षण्मुखः इत्यत्र यः शकारः अस्ति सः शकारः। विशिलृ धातुः मूर्धन्यशकारोपेतः। अतः लेबन्तरूपे अपि मूर्धन्यः शकारः एव, न तो तालव्यः शकारः। अतः परिविश्य अथवा परिवेश्य यत्किमपि कथ्यताम् उभयत्रापि शकारः मूर्धन्यः शकारः एव। अग्रिमं वाक्यमस्ति, मन्त्री सैनिकान् आज्ञप्य निर्गतवान्। आज्ञप्य निर्गतवान्। आज्ञप्य इति असाधु। अत्र ज्ञ ह्रस्व अकारोपेतं रूपम् अस्ति आज्ञप्य इति, तद् असाधु। आज्ञाप्य इति प्रयोक्तव्यम्। दीर्घोपेतं रूपम् आज्ञाप्य इति प्रयोक्तव्यम्। ज्ञाधातोः निचि निष्ठा प्रत्यये परे वादान्त शान्त इत्यादि ज्ञप्ताः इति सूत्रेण ह्रस्व विधानम्। कुत्रचित् ह्रस्वं भवति, तेन अहम् आज्ञप्तः, सः माम् आज्ञप्तवान्। उभयत्रापि ह्रस्वमस्ति। किमर्थमिति चेत् तत्र निष्ठा प्रत्ययः। निष्ठा नाम क्तवतु। आज्ञप्तः इत्यत्र क्तप्रत्ययः, आज्ञप्तवान् इत्यत्र क्तवतु प्रत्ययः। निष्ठा प्रत्ययः अस्ति चेत् तदा वादान्त शान्त इत्यादि इत्यादि सूत्रेण ह्रस्वस्य विधानमस्ति। क्तक्तवतु निष्ठा शब्देन निर्दिश्येते। आज्ञाप्य इत्यत्र निष्ठा प्रत्ययः नास्ति, लेप् प्रत्ययः। सः न निष्ठा प्रत्ययः, अतः ह्रस्वः न भवति। तस्मात् आज्ञाप्य इति एकमेव रूपम्। आज्ञाप्य इत्येव। क्तवतु प्रत्यये तु आज्ञापितवान् आज्ञप्तवान् इति रूपद्वयमस्ति। निष्ठा प्रत्यये सति, नाम क्तवतु प्रत्यये सति क्तप्रत्यये सति रूपद्वयमस्ति। क्तवतु प्रत्यये सति आज्ञापितवान् आज्ञप्तवान् इति रूपद्वयम्। क्तप्रत्यये सति आज्ञप्तः तथैव आज्ञाप्तः रूपद्वयमपि भवति क्तप्रत्यये सति। किन्तु लेप् प्रत्यये सति आज्ञाप्य इत्येव रूपं भवति। अग्रिमं वाक्यमस्ति, एतत् तस्मै प्रतिदत्त्वा आगच्छतु। कश्चन किमपि वस्तु आनयितुम् उक्तवान्, एषः गतवान् आनीतवान्, यदपेक्षितं तद् न आनीतवान्, अन्यत् आनीतवान्। अतः एतद् तस्मै प्रतिददातु, अनन्तरं भवान् आगच्छतु इति वदति। प्रतिददातु आगच्छतु। कथं वदति? एतत् प्रतिदत्त्वा आगच्छतु इति वदति। प्रतिदत्त्वा इति न वक्तव्यम्, प्रतिदाय इति प्रयोक्तव्यम्। किमर्थम् इति चेत् प्रतिदत्त्वा इति अपशब्दः। दा धातोः क्त्वा प्रत्यये सति दत्त्वा इति रूपम्। उपसर्गयोगे तु समासे अनन्यपूर्वे क्त्वो लेप् इति सूत्रेण क्त्वः नाम क्त्वो लेप् आदेशः।
तदा प्रतिदाय इति रूपम्। उपसर्गयोगे ल्यप् नित्यः, अतः प्रतिदत्वा इति रूपम् अशुद्धम्। प्रतिददाति, अतः प्रति इति उपसर्गः अस्ति इति कदाचित् वयं विस्मरामः। प्रतिदत्वा आगच्छतु इति वदामः, न वक्तव्यं प्रतिदाय आगच्छतु इति वक्तव्यम्। अन्तिमं वाक्यम् अस्मिन् अध्याये। आरक्षकं दृष्ट्वा चोरः निगूह्य स्थितवान्। आरक्षकः आगच्छन् अस्ति, दूरात् चोरः तं दृष्टवान्, दृष्ट्वा सः निगूह्य स्थितवान्। निलीय इति वक्तव्यं, निलीय स्थितवान् इति, अथवा आत्मानं निगूह्य, आत्मानं निगूह्य इति वा प्रयोक्तव्यम्। चोरः आरक्षकं दृष्ट्वा निलीय स्थितवान्, अथवा आरक्षकं दृष्ट्वा आत्मानं निगूह्य स्थितवान् इति वक्तव्यम्। संवरणार्थकः गुः धातुः सकर्मकः। निगूह्य इत्यत्र संवरणार्थकः गुः धातुः, गुः संवरणे इति धातुः। तस्मात् स्पष्टं यत् निगूह्य इत्यस्य किमपि कर्म स्यादेव इति। चोरः निगूह्य स्थितवान् इति वदति, कर्म किम्? आत्मानं निगूह्य, कर्म आवश्यकम्। आत्मानं निगूह्य इति प्रयोगे तु कर्मणः उपादानात् न कापि विप्रतिपत्तिः। निगूह्य इति वदति, कर्म अस्ति, आत्मा इति कर्म, अतः आत्मानं निगूह्य स्थितवान् इति कथने न कोऽपि दोषः। यदि तद् न इष्यते तर्हि अकर्मकः नि लीङ् श्लेषणे धातुः इत्येषः धातुः प्रयुज्यताम्। लीयते, निलीयते, निलीय, सः निलीय स्थितवान्। किं निलीय इति प्रश्नः न भवति। किमर्थमिति चेत् धातुः अकर्मकः अस्ति। तस्मात् कारणात् कर्मणः प्रसक्तिरेव नास्ति। निलीय तिष्ठति अथवा निलीय स्थितवान् इति कथनेन इष्टसिद्धिः भवति। मार्गद्वयम्, आरक्षकं दृष्ट्वा चोरः निलीय स्थितवान् अथवा आत्मानं निगूह्य स्थितवान् इति वा वक्तुं शक्यम्। एवं क्त्वा प्रत्ययस्य विषये विशदं चिन्तनं कृतमस्ति अस्मिन् सप्तमे अध्याये। एतेन शुद्धिकौमुदी ग्रन्थे 7 अध्यायाः समाप्ताः। पुनः 8मे अध्याये समासानां विषये किञ्चित् चिन्तनं कृतमस्ति विस्तरेण। 9मे अध्याये संख्यानां कथने कुत्र कुत्र दोषाः सम्भवन्ति, शुद्धं रूपं किम् इत्यस्य चिन्तनं कृतमस्ति। तावता वस्तुतः ग्रन्थस्य समाप्तिः भवति। पुनः 11 अध्याये भ्रमजनकाः केचन प्राचीनाः प्रयोगाः। वयम् एवं न भवति इति वदामः, किन्तु प्राचीनैः तथा प्रयोगः कृतः अस्ति। तादृशाः केचन भ्रमजनकाः प्राचीनाः प्रयोगाः, तद्विषये किञ्चित् चिन्तनं कृतमस्ति। तदनन्तरं परिशिष्टम् अन्यत् सर्वमपि। एवं 11 अध्यायाः सन्ति। अस्माभिस्तु द्वितीय अध्यायतः सप्तम अध्यायपर्यन्तं 6 अध्यायानाम् अध्ययनं कृतमस्ति। कैश्चित् कारणैः शुद्धिकौमुदी वर्गः एषः अत्र समाप्तिं गच्छति। वयं मे मासस्य प्रथमदिनाङ्कपर्यन्तं निरन्तरम् एतावत् पर्यन्तं सप्ताहे 3 दिनानि एतस्मिन् वर्गे भागं गृहीतवन्तः। ये भागं गृहीतवन्तः तेभ्यः सर्वेभ्यः धन्यवादाः, अभिनन्दनानि। कथमपि पुस्तकं भवतां निकटे अस्ति एव,
अग्रिमं विशिष्य अध्यायद्वयं त्रयं वा स्वयमेव पठितुम् अर्हन्ति, पठन्तु। पुनः कदाचित् अवसरः लभ्यते चेत् पाठनं भवेत् एतेन क्रमेण, नो चेत् स्वयम् अध्ययनं कुर्वन्तु। कथमपि एतावत्पर्यन्तम् एतस्य विषये चिन्तनाय कश्चन अवसरः मयापि प्राप्तः अस्ति। तदर्थं भवद्भ्यः सर्वेभ्यः अहं धन्यवादान् वितरामि। एतेन सह शुद्धिकौमुदीवर्गः एषः सद्यः समाप्तिं गच्छति। सर्वेभ्यः नमो नमः।